लक्ष्मी वेंकटेश्वर स्वामी इष्ट देवता कुल देवता ग्राम देवता प्रेरणाय मनसोभिष्ट सिद्धेन ज्ञाता ज्ञात घृतदोष निवृत्तेन प्रायश्चित्त होमेन सांगोपांगेन भोर्भुवस्व स्वाहा प्रजापति श्री वासुदेवाय धन्नोम पूर्णपात्रं मे प्रताप्यात् पूर्णपात्रं मे अन्येन केन वृद्धयातुः दर्भेन वृद्धयातुः पूर्णपात्रं प्रताप्यात् इद्मबर्हि गंधं विसृज्यातुः पूर्णपात्रं विसृज्यातुः चवपात्राणि उद्धुत्यातु आज्यपात्राणि उद्धुत्यातुः आज्यं नियायातुः आज्यं नियायातुः आज्यं नियायातुः आज्यं नियायातु मरुरावर संवत्सर हर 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 गर्भादीनां पुलक उदकमस्यात् पुनः प्रज्वाल्या सवितुषे सवितानो विश्यते पुनः प्रदेशं वर्तताः ओम सवितुष्टाहित होतारवाः पुनन्तवां प्राधप्रक्तिरवां पृथिवीनो सहस्रम अग्नय स्वाहा प्रजापते श्री वासुदेवाय इदन्नवम अग्निं मूलतो श्रीनिपाणिं भवेशतः आद्यं सृष्टिकृतानस्य बिल्वतः सर्वे ऋतः बिल्वतं सर्वरूपस्तेनि बिल्वदेनेनि वर्धितः बिल्वतं कुशानक्षस्य सक्षितोक्षुतिनि शितयः आग्निं सर्वकृतक्षैणिं सर्वप्रोणिं भवेशतः एकं प्राण सर्व त्रीणिं सर्वता अग्निं सर्वकृते नवः अग्नवे स्वाहा अग्निया यधन्नवम केचित् केचित्तुः अभिघार्य एकं द्वि त्रीणि इद्म अभिघार्य इद्म अलङ्कृत्वा ब्रह्म अलङ्कृत्वा स्वयं जोष्वा अयन्तिद्म औतमो देवता अनुष्टुप चन्दः आदि सृष्टिकुटुभो मे विनियोगः ओम अयन्त इद्माहात्मानम् अयसा वयसे निवर्धस न्योयायन्ते निसर्वित प्रचात पूर्वय स्वाहा प्रजापति श्री वासुदेवाय यधन्नोम भारती रमण मुख्य प्राणांतर्गत मत्स्य कूर्म लक्ष्मी नृसिंहस्वामी देवता सुप्रीता सुप्रसन्न वरदा भवन्तु अपा बैठ पे इनको पापन दिन पे लोकमग्नेः अश्विनं सपुत्रणं वीरवन्तं गोमन्तं रयं नसते स्वस्तिः स्वस्ति किंचामि साकवरा అడగ తీసుకోరా గుళ్ళో ఉంటాయి సార్ నారసింహాయ ఇదన్నోమ మీరు నారాయణ నారాయణ అని అందరూ కూర్చో ఎవరైనా అనొచ్చు వజ్రణకాయ విద్మహే దీక్షధనుష్టాయ ధీమహి తన్నో నారసింహ ప్రచోదయాత్ స్వాహా నారసింహాయ ఇదన్నోమ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा विष्णुवे धन्नोम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा महालक्ष्मी धन्नोम आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुम प्रचोदयात् स्वाहा आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुम प्रचोदयात् स्वाहा आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुम प्रचोदयात् स्वाहा आंजनेयाय धन्नवम अथ प्रधन उतयः ओम आकुष्टो देवता अनुष्टुप चंदः सूर्यग्रह प्रसाद सिद्धते सूर्यग्रहाः अधिदेवता प्रतिदेवता सहितः तद्दशांश आद्यचरु समिद्धो मे विनियोगः ओम आकृष्टेन तदसा वर्तमानो निवेशन्नमृतन्मत्यञ्च हिरण्ययेन सवितारतेन आदेवो याति भूनानि पश्यन्
स्वाहा ओम आकृष्टेन सा वर्धमानो निवेशन्नमृतन्मत्यं च हिरण्येन सवितारतेन आदेवो याति भूनानि पश्यन् स्वाहा ओम गणानान्त्वा गणपतिगुं भवामहे कविं कवीनामुपवस्त्रवस्त्रवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदः आनशृण्वन्नोदभिः सीदसाधनं स्वाहा ओम गणानान्त्वा गणपतिगुं भवामहे कविं कवीनामुपवस्त्रवस्त्रवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदः आनशृण्वन्नोदभिः सीदसाधनं स्वाहा ओम ह्रीं क्लीं कं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा वसमानाय इदन्नवम सुरे ओम ह्रीं क्लीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं जनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय स्वाहा ओम ह्रीं क्लीं गं गं गणपतये वरवरदं ये सर्वजनं ये वसमानाय